नमस्ते भार्गवश्रेष्ठ देवदानवपूजितो वृष्टिरोधप्रकर्त्रे च वृष्टिकर्त्रे नमो नमः। देवयानी पितस्तुभ्यं वेदवेदाङ्गपारगः परेण तपसा शुद्ध शङ्करो लोकशङ्करः। प्राप्तो विद्यां जीवनाख्यां तस्मै शुक्रात्मने नमः। नमस्तस्मै भगवते भृगुपुत्राय वेदसे तारामण्डलमध्यस्थ स्वभाषाभसिताम्बरः। यस्योदये जगत्सर्वं मङ्गलारम्भवेदिह। अस्तं यात्ये हरिष्टं स्यात् तस्मै मङ्गलरूपिणे। त्रिपुरावासिनो दैत्यान् शिवबाणप्रपीडितान् विद्याजीव यच्छुक्रो नमस्ते भृगुनन्दन। ययाति गुरुवे तुभ्यं नमस्ते कविनन्दन। बलिराज्यप्रदो जीवस् तस्मै जीवात्मने नमः। भार्गवाय नमस्तुभ्यं पूर्वगीर्वाणवन्दितं। जीवपुत्राय यो विद्यां प्रादात् तस्मै नमो नमः। नमः शुक्राय काव्याय भृगुपुत्राय धीमहि। नमः कारणरूपाय नमस्ते कारणात्मने। स्तवरायमिदं पुण्यं भार्गवस्य महात्मनः। यः पठेत् शृणुयाद्वापि लभते वाञ्छितं फलम्। पुत्रकामो लभेत् पुत्रान् श्रीकामो लभते श्रियं। राज्यकामो लभेत् राज्यं स्त्रीकामो स्त्रीमुत्तमां। भृगुवारे प्रयत्नेन पठितव्यं सामहितः। अन्यवारे तु होरायां पूजयेत् भृगुनन्दनं। रोगार्तो मुच्यते रोगात् भयार्तो मुच्यते भयात्। नमस्ते भार्गवश्रेष्ठ देवदानवपूजितो वृष्टिरोधप्रकर्त्रे च वृष्टिकर्त्रे नमो नमः। देवयानी पितस्तुभ्यं वेदवेदाङ्गपारगः परेण तपसा शुद्ध शङ्करो लोकशङ्करः। प्राप्तो विद्यां जीवनाख्यां तस्मै शुक्रात्मने नमः। नमस्तस्मै भगवते भृगुपुत्राय वेदसे तारामण्डलमध्यस्थ स्वभाषाभसिताम्बरः। यस्योदये जगत्सर्वं मङ्गलारम्भवेदिह। अस्तं यात्ये हरिष्टं स्यात् तस्मै मङ्गलरूपिणे। त्रिपुरावासिनो दैत्यान् शिवबाणप्रपीडितान् विद्याजीव यच्छुक्रो नमस्ते भृगुनन्दन। ययाति गुरुवे तुभ्यं नमस्ते कविनन्दन। बलिराज्यप्रदो जीवस् तस्मै जीवात्मने नमः। भार्गवाय नमस्तुभ्यं पूर्वगीर्वाणवन्दितं। जीवपुत्राय यो विद्यां प्रादात् तस्मै नमो नमः। नमः शुक्राय काव्याय भृगुपुत्राय धीमहि। नमः कारणरूपाय नमस्ते कारणात्मने। स्तवरायमिदं पुण्यं भार्गवस्य महात्मनः। यः पठेत् शृणुयाद्वापि लभते वाञ्छितं फलम्। पुत्रकामो लभेत् पुत्रान् श्रीकामो लभते श्रियं। राज्यकामो लभेत् राज्यं स्त्रीकामो स्त्रीमुत्तमां। भृगुवारे प्रयत्नेन पठितव्यं सामहितः। अन्यवारे तु होरायां पूजयेत् भृगुनन्दनं। रोगार्तो मुच्यते रोगात् भयार्तो मुच्यते भयात्। नमस्ते भार्गवश्रेष्ठ देवदानवपूजितो वृष्टिरोधप्रकर्त्रे च वृष्टिकर्त्रे नमो नमः। देवयानी पितस्तुभ्यं वेदवेदाङ्गपारगः परेण तपसा शुद्ध शङ्करो लोकशङ्करः। प्राप्तो विद्यां जीवनाख्यां तस्मै शुक्रात्मने नमः। नमस्तस्मै भगवते भृगुपुत्राय वेदसे तारामण्डलमध्यस्थ स्वभाषाभसिताम्बरः। यस्योदये जगत्सर्वं मङ्गलारम्भवेदिह। अस्तं यात्ये हरिष्टं स्यात् तस्मै मङ्गलरूपिणे। त्रिपुरावासिनो दैत्यान् शिवबाणप्रपीडितान् विद्याजीव यच्छुक्रो नमस्ते भृगुनन्दन। ययाति गुरुवे तुभ्यं नमस्ते कविनन्दन। बलिराज्यप्रदो जीवस् तस्मै जीवात्मने नमः। भार्गवाय नमस्तुभ्यं पूर्वगीर्वाणवन्दितं। जीवपुत्राय यो विद्यां प्रादात् तस्मै नमो नमः। नमः शुक्राय काव्याय भृगुपुत्राय धीमहि। नमः कारणरूपाय नमस्ते कारणात्मने। स्तवरायमिदं पुण्यं भार्गवस्य महात्मनः। यः पठेत् शृणुयाद्वापि लभते वाञ्छितं फलम्। पुत्रकामो लभेत् पुत्रान् श्रीकामो लभते श्रियं। राज्यकामो लभेत् राज्यं स्त्रीकामो स्त्रीमुत्तमां। भृगुवारे प्रयत्नेन पठितव्यं सामहितः। अन्यवारे तु होरायां पूजयेत् भृगुनन्दनं। रोगार्तो मुच्यते रोगात् भयार्तो मुच्यते भयात्। नमस्ते भार्गवश्रेष्ठ देवदानवपूजितो वृष्टिरोधप्रकर्त्रे च वृष्टिकर्त्रे नमो नमः। देवयानी पितस्तुभ्यं वेदवेदाङ्गपारगः
परेण तपसा शुद्धो शङ्करो लोकशङ्करः प्राप्तो विद्यां जीवनाख्यां तस्मै शुकरात्मने नमः। नमस्तस्मै भगवते भृगुपुत्राय वेदसे तारामण्डलमध्यस्थो स्वभाषाभसिताम्बरः यस्योदये जगत्सर्वं मङ्गलारम्भवेदिह अस्तं यात्ये हरिष्टं स्यात्तस्मै मङ्गलरूपिणे त्रिपुरावासिनो दैत्यान् शिवबाणप्रपीडितान् विद्याजीव यच्छुक्रो नमस्ते भृगुनन्दन ययाति गुरुवे तुभ्यं नमस्ते कविनन्दन बलिराज्यप्रदो जीवस् तस्मै जीवात्मने नमः। भार्गवाय नमस्तुभ्यं पूर्वगीर्वाणवन्दितं जीवपुत्राय यो विद्यां प्रादातस्मै नमो नमः। नमः शुक्राय काव्याय भृगुपुत्राय धीमहि नमः कारणरूपाय नमस्ते कारणात्मने स्तवरायमिदं पुण्यं भार्गवस्य महात्मनः यः पठेत् शृणुयाद्वापि लभते वाञ्छितं फलं पुत्रकामो लभेत् पुत्रान् श्रीकामो लभते श्रियं राज्यकामो लभेत् राज्यं स्त्रीकामो स्त्रियमुत्तमां भृगुवारे प्रयत्नेन पठितव्यं सामहितः अन्यवारे तु होरायां पूजयेत् भृगुनन्दनं रोगार्तो मुच्यते रोगात् भयार्तो मुच्यते भयात्। नमस्ते भार्गवश्रेष्ठो देवदानवपूजितो वृष्टिरोधप्रकर्त्रे च वृष्टिकर्त्रे नमो नमः। देवयानी पितस्तुभ्यं वेदवेदाङ्गपारगः परेण तपसा शुद्धो शङ्करो लोकशङ्करः प्राप्तो विद्यां जीवनाख्यां तस्मै शुकरात्मने नमः। नमस्तस्मै भगवते भृगुपुत्राय वेदसे तारामण्डलमध्यस्थो स्वभाषाभसिताम्बरः यस्योदये जगत्सर्वं मङ्गलारम्भवेदिह अस्तं यात्ये हरिष्टं स्यात्तस्मै मङ्गलरूपिणे त्रिपुरावासिनो दैत्यान् शिवबाणप्रपीडितान् विद्याजीव यच्छुक्रो नमस्ते भृगुनन्दन ययाति गुरुवे तुभ्यं नमस्ते कविनन्दन बलिराज्यप्रदो जीवस् तस्मै जीवात्मने नमः। भार्गवाय नमस्तुभ्यं पूर्वगीर्वाणवन्दितं जीवपुत्राय यो विद्यां प्रादातस्मै नमो नमः। नमः शुक्राय काव्याय भृगुपुत्राय धीमहि नमः कारणरूपाय नमस्ते कारणात्मने स्तवरायमिदं पुण्यं भार्गवस्य महात्मनः यः पठेत् शृणुयाद्वापि लभते वाञ्छितं फलं पुत्रकामो लभेत् पुत्रान् श्रीकामो लभते श्रियं राज्यकामो लभेत् राज्यं स्त्रीकामो स्त्रियमुत्तमां भृगुवारे प्रयत्नेन पठितव्यं सामहितः अन्यवारे तु होरायां पूजयेत् भृगुनन्दनं रोगार्तो मुच्यते रोगात् भयार्तो मुच्यते भयात्। नमस्ते भार्गवश्रेष्ठो देवदानवपूजितो वृष्टिरोधप्रकर्त्रे च वृष्टिकर्त्रे नमो नमः। देवयानी पितस्तुभ्यं वेदवेदाङ्गपारगः परेण तपसा शुद्धो शङ्करो लोकशङ्करः प्राप्तो विद्यां जीवनाख्यां तस्मै शुकरात्मने नमः। नमस्तस्मै भगवते भृगुपुत्राय वेदसे तारामण्डलमध्यस्थो स्वभाषाभसिताम्बरः यस्योदये जगत्सर्वं मङ्गलारम्भवेदिह अस्तं यात्ये हरिष्टं स्यात्तस्मै मङ्गलरूपिणे त्रिपुरावासिनो दैत्यान् शिवबाणप्रपीडितान् विद्याजीव यच्छुक्रो नमस्ते भृगुनन्दन ययाति गुरुवे तुभ्यं नमस्ते कविनन्दन बलिराज्यप्रदो जीवस् तस्मै जीवात्मने नमः। भार्गवाय नमस्तुभ्यं पूर्वगीर्वाणवन्दितं जीवपुत्राय यो विद्यां प्रादातस्मै नमो नमः। नमः शुक्राय काव्याय भृगुपुत्राय धीमहि नमः कारणरूपाय नमस्ते कारणात्मने स्तवरायमिदं पुण्यं भार्गवस्य महात्मनः यः पठेत् शृणुयाद्वापि लभते वाञ्छितं फलं पुत्रकामो लभेत् पुत्रान् श्रीकामो लभते श्रियं राज्यकामो लभेत् राज्यं स्त्रीकामो स्त्रियमुत्तमां भृगुवारे प्रयत्नेन पठितव्यं सामहितः अन्यवारे तु होरायां पूजयेत् भृगुनन्दनं रोगार्तो मुच्यते रोगात् भयार्तो मुच्यते भयात्। नमस्ते भार्गवश्रेष्ठो देवदानवपूजितो वृष्टिरोधप्रकर्त्रे च वृष्टिकर्त्रे नमो नमः। देवयानी पितस्तुभ्यं वेदवेदाङ्गपारगः परेण तपसा शुद्धो शङ्करो लोकशङ्करः प्राप्तो विद्यां जीवनाख्यां तस्मै शुकरात्मने नमः। नमस्तस्मै भगवते भृगुपुत्राय वेदसे
तारामण्डलमध्यस्थो स्वभाषाभसिताम्बरः यस्योदये जगत्सर्वं मङ्गलारम्भवेदिह अस्तं यात्ये हरिष्टं स्यात्तस्मै मङ्गलरूपिणे त्रिपुरावासिनो दैत्यान् शिवबाणप्रपीडितान् विद्याजीव यच्छुक्रो नमस्ते भृगुनन्दन ययाति गुरुवे तुभ्यं नमस्ते कविनन्दन बलिराज्य प्रदो जीवस् तस्मै जीवात्मने नमः भार्गवाय नमस्तुभ्यं पूर्वगीर्वाणवन्दितं जीवपुत्राय यो विद्यां प्रादातस्मै नमो नमः नमः शुक्राय काव्याय भृगुपुत्राय धीमहि नमः कारणरूपाय नमस्ते कारणात्मने स्तवरायमिदं पुण्यं भार्गवस्य महात्मनः यः पठेत् शृणुयाद्वापि लभते वाञ्छितं फलं पुत्रकामो लभेत् पुत्रान् श्रीकामो लभते श्रियं राज्यकामो लभेत् राज्यं स्त्रीकामो स्त्रीमुत्तमां भृगुवारे प्रयत्नेन पठितव्यं सामहितः अन्यवारे तु होरायां पूजयेत् भृगुनन्दनं रोगार्तो मुच्यते रोगात् भयार्तो मुच्यते भयात् नमस्ते भार्गवश्रेष्ठो देवदानवपूजितो वृष्टिरोधप्रकर्त्रे च वृष्टिकर्त्रे नमो नमः देवयानी पितस्तुभ्यं वेदवेदाङ्गपारगः परेणतपसा शुद्धो शङ्करो लोकशङ्करः प्राप्तो विद्यां जीवनाख्यां तस्मै शुक्रात्मने नमः नमस्तस्मै भगवते भृगुपुत्राय वेदसे तारामण्डलमध्यस्थो स्वभाषाभसिताम्बरः यस्योदये जगत्सर्वं मङ्गलारम्भवेदिह अस्तं यात्ये हरिष्टं स्यात्तस्मै मङ्गलरूपिणे त्रिपुरावासिनो दैत्यान् शिवबाणप्रपीडितान् विद्याजीव यच्छुक्रो नमस्ते भृगुनन्दन ययाति गुरुवे तुभ्यं नमस्ते कविनन्दन बलिराज्य प्रदो जीवस् तस्मै जीवात्मने नमः भार्गवाय नमस्तुभ्यं पूर्वगीर्वाणवन्दितं जीवपुत्राय यो विद्यां प्रादातस्मै नमो नमः नमः शुक्राय काव्याय भृगुपुत्राय धीमहि नमः कारणरूपाय नमस्ते कारणात्मने स्तवरायमिदं पुण्यं भार्गवस्य महात्मनः यः पठेत् शृणुयाद्वापि लभते वाञ्छितं फलं पुत्रकामो लभेत् पुत्रान् श्रीकामो लभते श्रियं राज्यकामो लभेत् राज्यं स्त्रीकामो स्त्रीमुत्तमां भृगुवारे प्रयत्नेन पठितव्यं सामहितः अन्यवारे तु होरायां पूजयेत् भृगुनन्दनं रोगार्तो मुच्यते रोगात् भयार्तो मुच्यते भयात् नमस्ते भार्गवश्रेष्ठो देवदानवपूजितो वृष्टिरोधप्रकर्त्रे च वृष्टिकर्त्रे नमो नमः देवयानी पितस्तुभ्यं वेदवेदाङ्गपारगः परेणतपसा शुद्धो शङ्करो लोकशङ्करः प्राप्तो विद्यां जीवनाख्यां तस्मै शुक्रात्मने नमः नमस्तस्मै भगवते भृगुपुत्राय वेदसे तारामण्डलमध्यस्थो स्वभाषाभसिताम्बरः यस्योदये जगत्सर्वं मङ्गलारम्भवेदिह अस्तं यात्ये हरिष्टं स्यात्तस्मै मङ्गलरूपिणे त्रिपुरावासिनो दैत्यान् शिवबाणप्रपीडितान् विद्याजीव यच्छुक्रो नमस्ते भृगुनन्दन ययाति गुरुवे तुभ्यं नमस्ते कविनन्दन बलिराज्य प्रदो जीवस् तस्मै जीवात्मने नमः भार्गवाय नमस्तुभ्यं पूर्वगीर्वाणवन्दितं जीवपुत्राय यो विद्यां प्रादातस्मै नमो नमः नमः शुक्राय काव्याय भृगुपुत्राय धीमहि नमः कारणरूपाय नमस्ते कारणात्मने स्तवरायमिदं पुण्यं भार्गवस्य महात्मनः यः पठेत् शृणुयाद्वापि लभते वाञ्छितं फलं पुत्रकामो लभेत् पुत्रान् श्रीकामो लभते श्रियं राज्यकामो लभेत् राज्यं स्त्रीकामो स्त्रीमुत्तमां भृगुवारे प्रयत्नेन पठितव्यं सामहितः अन्यवारे तु होरायां पूजयेत् भृगुनन्दनं रोगार्तो मुच्यते रोगात् भयार्तो मुच्यते भयात् नमस्ते भार्गवश्रेष्ठो देवदानवपूजितो वृष्टिरोधप्रकर्त्रे च वृष्टिकर्त्रे नमो नमः देवयानी पितस्तुभ्यं वेदवेदाङ्गपारगः परेणतपसा शुद्धो शङ्करो लोकशङ्करः प्राप्तो विद्यां जीवनाख्यां तस्मै शुक्रात्मने नमः नमस्तस्मै भगवते भृगुपुत्राय वेदसे तारामण्डलमध्यस्थो स्वभाषाभसिताम्बरः यस्योदये जगत्सर्वं मङ्गलारम्भवेदिह अस्तं यात्ये हरिष्टं स्यात्तस्मै मङ्गलरूपिणे
त्रिपुरावासिनो दैत्यान् शिवबाणप्रपीडितान् विद्याजीव यच्छुक्रो नमस्ते भृगुनन्दन ययाति गुरुवे तुभ्यं नमस्ते कविनन्दन बलिराज्यप्रदो जीवस् तस्मै जीवात्मने नमः भार्गवाय नमस्तुभ्यं पूर्वगीर्वाणवन्दितं जीवपुत्राय यो विद्यां प्रादातस्मै नमो नमः नमः शुक्राय काव्याय भृगुपुत्राय धीमहि नमः कारणरूपाय नमस्ते कारणात्मने स्तवरायमिदं पुण्यं भार्गवस्य महात्मनः यः पठेत् शृणुयाद्वापि लभते वाञ्छितं फलम् पुत्रकामो लभेत् पुत्रान् श्रीकामो लभते श्रियं राज्यकामो लभेत् राज्यं स्त्रीकामो स्त्रीमुत्तमां भृगुवारे प्रयत्नेन पठितव्यं सामहितः अन्यवारे तु होरायां पूजयेत् भृगुनन्दनं रोगार्तो मुच्यते रोगात् भयार्तो मुच्यते भयात् नमस्ते भार्गवश्रेष्ठ देवदानवपूजितो वृष्टिरोधप्रकर्त्रे च वृष्टिकर्त्रे नमो नमः देवयानी पितस्तुभ्यं वेदवेदाङ्गपारगः परेण तपसा शुद्ध शङ्करो लोकशङ्करः प्राप्तो विद्यां जीवनाख्यां तस्मै शुक्रात्मने नमः नमस्तस्मै भगवते भृगुपुत्राय वेदसे तारामण्डलमध्यस्थ स्वभाषाभसिताम्बरः यस्योदये जगत्सर्वं मङ्गलारम्भवेदिह अस्तं यात्ये हरिष्टं स्यात्तस्मै मङ्गलरूपिणे त्रिपुरावासिनो दैत्यान् शिवबाणप्रपीडितान् विद्याजीव यच्छुक्रो नमस्ते भृगुनन्दन ययाति गुरुवे तुभ्यं नमस्ते कविनन्दन बलिराज्यप्रदो जीवस् तस्मै जीवात्मने नमः भार्गवाय नमस्तुभ्यं पूर्वगीर्वाणवन्दितं जीवपुत्राय यो विद्यां प्रादातस्मै नमो नमः नमः शुक्राय काव्याय भृगुपुत्राय धीमहि नमः कारणरूपाय नमस्ते कारणात्मने स्तवरायमिदं पुण्यं भार्गवस्य महात्मनः यः पठेत् शृणुयाद्वापि लभते वाञ्छितं फलम् पुत्रकामो लभेत् पुत्रान् श्रीकामो लभते श्रियं राज्यकामो लभेत् राज्यं स्त्रीकामो स्त्रीमुत्तमां भृगुवारे प्रयत्नेन पठितव्यं सामहितः अन्यवारे तु होरायां पूजयेत् भृगुनन्दनं रोगार्तो मुच्यते रोगात् भयार्तो मुच्यते भयात्